ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम आपवस्वसहस्रिणं रयिंसो ओमसुवीर्यम् अस्मे श्रवांसि धारया इषमूर्जं च पिन्वस इन्द्राय मत्सरिन्तमः चमूष्वानिषे एदसे सुत इन्द्राय विष्णवे सोमः कलशे अक्षरत मधुमान् अस्तु वायवे एते असृग्रमाशवो तिह्वरांसि बभ्रवाः सोमा ऋतस्य धारया इन्द्रं वर्धन्तो अप्तुरः कृण्वन्तो विश्वमार्यम् अपघ्नन्तो अरावणः सुता अनुस्वमारजोऽभ्यर्षन्ति बभ्रवाः इन्द्रं गच्छन्त इन्दवः अयापवस्वधारया यया सूर्यमरो ओचयः हिन्वानो मानुषेरपः अयुक्तसूर एतशम्पवमानो मनावधे अन्तरिक्षेण यातवे उतत्या हरितो दशसूरो अयुक्तयातवे इन्दुरिन्द्र इति ब्रुवन् परेतो वायवे सुतं गिर इन्द्राय मत्सरम् अव्यो वारे एषु सिञ्चता पवमानविदारयिमस्मभ्यं सोमदुष्टरं यो दूर्णाशो वनुष्यता अभ्यस्य सहस्रिणं रयिङ्गोमन्तमश्विनम् अभिवाजमुतश्रवाः सोमो देवो न सूर्यो द्रिभिः पवते सुतः दधा नः कलशे रसम् एते धामान्यार्या शुक्राऋतस्य धारया वाजङ्गोमन्तमक्षरन् सुता इन्द्राय वज्रिणे सोमा आसो दध्या आशिरः पवित्रमत्यक्षरन् प्रसो मधुमत्तमो राये अर्ष पवित्र मदो योदे भवेतमः तमीमृजन्त्याय वो हरिन्नदेषु वाजिनम् इन्दुमिन्द्राय मत्सरम् आपवस्वहिरण्यवदश्वा वत्सोमवीरवत वाजङ्गोमन्तमाभरा परिवाजेन वा आजयुमव्यो वारे एष सिञ्चता इन्द्राय मधुमत्तमं कविं मृजन्तिमर्यं धीभिर्विप्रा अवस्यवाः वृषाकनिक्रदश्यते वृषणं धीभिरप्तुरं सोममृतस्य धारया मते विप्राः समस्वरन् पवस्वदेवायुषगिन्द्रं गच्छतु ते मदाः वायुमारो ओहधर्मणा पवमाननितो ओशसे रयिंसो ओमश्रवाय्यं प्रियः समुद्रमाविशा अपघ्नन् पवसे मृदः क्रतुवित्सो ओममत्सरः नुदस्वादे एव युञ्जनम् पवमाना असृक्षत सोमा शुक्रास पवमाना असृक्षत सोमा शुक्रास इन्दवः अभिविश्वा निकाव्या पवमानास आशवः शुभ्रा असृग्रमिन्दवः घ्नन्तो विश्वा अपद्विषाः पवमाना दिवस्पर्यन्तरिक्षादसृक्षता पृथिव्या अधिसानवे पुनानस्सो ओमधार एन्दो विश्वा अपसृधाः जहिरक्षांसि सुक्रतो अपघ्नन्सो ओमरक्षसोऽभ्यर्षकनिक्रदत द्युमन्तं शुष्ममुत्तमम् अस्मे वसो निधारय सोम दिव्यानि पार्थिवा इन्दो विश्वा निवार्या ॐ शान्तिः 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 हरिः ॐ।